wishing all the viewers and subscribers a very happy Navaratri festival. In this video, we are going to see Navaratri Golu in various temples. Some of them are huge, massive, and very beautiful. Namaskar, welcome to Satish Shankar's Vibes. चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानंदिनी हरिसुंदरी पाशांकुशेक्षुकोदंड पद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः उवाच जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्पिके जय नारायणि शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरि श्रीदे जयर्धिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मि महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहनादिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहा घनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव Thank you.
क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यं तुच्चाटनादीनि कर्माणि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रवृन्देन भक्तितः न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येतु सर्वमुच्चाटनादिकम् समग्राण्यपि सेत्स्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु
तच्च गुह्यं चकारसः समाप्नोति सपुण्येन ताम यथावन्निमन्त्रणाम्। Thank you.